ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सरलसंस्कृतगीताश्रवणाय सर्वेषां स्वागतम्। इदानीं वयं पञ्चदशाध्यायं पठामः। भगवद्गीतायाः पञ्चदशाध्याये षोडशश्लोकः अस्माभिः पठितः। द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थो अक्षर उच्यते इति। अत्र विषयः कः? ततः प्राक् श्रीकृष्णः किम् उक्तवान्? परमात्मा, श्रीकृष्णः इत्युक्ते परमात्मनः वाक् एव। किम् उक्तवान्? अहं सर्वेषां भूतानां सर्वस्य चाहं हृदि सन्निविष्टः, सर्वेषां भूतानाम् अन्तःकरणे अहं सन्निविष्टः, सम्यक् निविष्टः, सम्यक् प्रविष्टः इति उक्तवान्। अनन्तरं च पुरुषद्वयम् उक्तवान्। षोडशश्लोके पुरुषद्वयं, क्षरः पुरुषः अक्षरः पुरुषः इति। क्षरः इत्युक्ते नश्यति इति, अक्षरः इत्युक्ते न विनश्यति इति। क्षरः इत्युक्ते कः? अन्तःकरणावच्छिन्नं चैतन्यं जीवः। जीवस्य शरीरं वर्तते। जीवस्य शरीरं पञ्चभूतेभ्यः एव निष्पन्नमस्ति खलु। पञ्चभूतेभ्यः एव, पञ्चभूतानां परिणामवशादेव पञ्चभूतानां स्थूलांशाः, तत्र स्थूलांशाः इत्युक्ते तामसांशाः अत्र शरीररूपेण परिणमन्ति। अनन्तरं च पञ्चभूतानां तत्र रजोगुणः किं भवति? रजसः अंशाः तत्र प्राणरूपेण भवन्ति। एवमेव सत्त्वांशाः, पञ्चभूतानां सत्त्वांशाः ते एव ते एव इन्द्रियाणि भवन्ति। एवं समष्टि सत्त्वांशाः मनः भवति। इत्येवम् अस्माकं शरीरम् इत्युक्ते स्थूलशरीरं सूक्ष्मशरीरं द्वावपि पञ्चभूतेभ्यः एव निष्पन्नमस्ति इति अत्र विषयः। अतः एव क्षरमस्ति, विनाशि। किञ्चित् कालं भवति, किञ्चित् कालं तिष्ठति, अनन्तरं जीर्णं भवति शरीरं जीर्णं भवति, विनश्यति अपि। एवम् अनन्तरं च अक्षरः पुरुषः इत्युक्ते किम्? मायावच्छिन्नं चैतन्यम् ईश्वरः इति। माया एव उपाधिः तस्य इति। ईश्वरः कस्मात् कारणात् अक्षरः इति उक्तवान् इत्युक्ते सः मायावच्छिन्न इत्युक्ते मायायाः प्रभावे नास्ति। वयं सर्वेपि जीवाः, वयं सर्वेपि मायायाः प्रभावे स्मः। परन्तु तत्र मायायाः अपि ईशः, मायायाः अपि ईशः सर्वदा माया भवति एव। सर्वदा इत्युक्ते परमात्मनः शक्तिः माया इति सर्वदा वर्तते एव। एवं सः ईश्वरः, तथापि मायावच्छिन्नं चैतन्यं यदा भवति तदानीं वयम् ईश्वरः इति वदामः। सोऽपि सः अक्षरः। परन्तु ताभ्यां विलक्षणं, ताभ्याम् इत्युक्ते शरः इति वर्तते। शरः इति जीवः। जीवस्य अन्य नामान्तरं किम् इत्युक्ते कार्योपाधिः इति। शरीरमेव कार्यं, कार्यमेव उपाधिः यस्य सः कार्योपाधिः इति। शरीरमेव उपाधिः यस्य सः कार्योपाधिः। कारणं तस्य शरीराणां कार्यं किं, कारणं किम् इत्युक्ते सर्वेषां शरीराणां कारणम् ईश्वरः एव। ईश्वरः मायावच्छिन्नं चैतन्यं, सः कारणोपाधिः इति उच्यते। ईश्वरः इति कारणोपाधिः, अर्थात् कारणमेव उपाधिः यस्य सः कारणोपाधिः इति। एवं परन्तु तत्र उभयत्रापि उभयत्रापि किं वर्तते? उपाधिः वर्तते। अर्थात् सोपाधिकम् इति वदामः। उपाधिः, सा प्लस् उपाधिः सोपाधिः, दट् मीन्स् वित् उपाधिः इति आङ्ग्लभाषायां। सोपाधिक इत्युक्ते वित् उपाधिः, असोसियेटेड् वित् उपाधिः इति। जीवः अपि सोपाधिकः, जीवः इति सोपाधिकः, तत्रापि सोपाधिकः। जीवस्य उपाधिः इत्युक्ते क्षरं, दट् ईस् अर्थात् शरीरम्। अत्र माया एव उपाधिः। द्वाभ्यां विलक्षणं किमपि अन्यत् अस्ति। किं तत् इत्युक्ते निरुपाधिकं। यस्य उपाधिरेव नास्ति, यस्य उपाधिरेव नास्ति, तदपि तस्य प्रभावेण एव एतानि सर्वाणि सर्वाणि भूतानि कार्याणि कुर्वन्ति खलु। एवं तस्मिन् विषये अनन्तरश्लोके वक्ष्यति। अनन्तरश्लोके अर्थात् सप्तदशश्लोके वक्ष्यति श्रीकृष्णः। श्रीनिवास कृपया श्लोकं पठतु। तथैवाचार्य।
उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः। उत्तमः पुरुषः तु अन्यः परमात्मा इति उदाहृतः यः लोकत्रयं लोकत्रयमिति एक एव शब्दः लोकत्रयम् आविश्य बिभर्ति अव्ययः ईश्वरः इति। तत्र किम् एकमेव वाक्यं वर्तते उत्तमः पुरुषः परमात्मा इति कथ्यते यः लोकत्रयम् आविश्य प्रविश्य सर्वाणि भूतानि बिभर्ति सर्वान् लोकान् बिभर्ति अथवा सर्वाणि भूतानि बिभर्ति अर्थात् धारयति इति तत्र वाक्यम्। उत्तमः उत्तमशब्दस्य अर्थः अस्मिन् श्लोके विषयः कः इत्युक्ते अत्र यः पुरुषः उच्यते सः क्षरात् विलक्षणः अक्षरादपि विलक्षणः इति भिन्नः इति वेदान्तशास्त्रेण कथा न वदन्ति। यदि वयं शङ्कराचार्याणां भाष्यं वा अन्यः व्याख्याः वा पश्यामः चेत् उत्तमः उत्कृष्टतमः पुरुषस्तु अन्यः अत्यन्तविलक्षणः इति लिखन्ति विलक्षणः इति न तु भिन्नः। भिन्नः इत्युक्ते तत्र द्वैतप्रसक्तिः भवति अयं भिन्नः अन्यः भिन्नः इति भिन्नत्वं नास्ति इति। एकमेव वस्तु बहुधा दृश्यते इति एकमेव शुद्धं चैतन्यम् उपाधिवशात् भिन्नभिन्नरूपेण दृश्यते इति स एव विषयः अत एव विलक्षणमिति वदामः न तु भिन्नम् इति न वदामः। उत्तमः अत्र अस्मिन् श्लोके निरुपाधिकब्रह्मविषये निरुपाधिकं किञ्चित् वर्तते निरुपाधिकब्रह्म इति वर्तते इत्येव निरुपाधिकब्रह्मविषये पूर्वमपि वयं बहुषु श्लोकेषु दृष्टवन्तः परन्तु अत्र तत्र किञ्चित् किं शरः पुरुषः अक्षरः पुरुषः पुरुषोत्तमः इति त्रिधा वयं पश्यामः। उत्तमः अर्थात् उत्कृष्टः इति कस्मात् उत्कृष्टः इत्युक्ते शङ्कराचार्याः लिखन्ति नित्यशुद्धबुद्धमुक्तस्वभावः इति लिखन्ति। नित्य प्रारम्भे अपि भाष्यस्य प्रारम्भे अपि अयम् अयं प्रयोगः आसीत् नित्यशुद्धबुद्धमुक्तस्वभावः इति आसीत् आरम्भे एव भगवद्गीतायाः आरम्भे एव। नित्यः शब्दस्य अर्थः कः नित्यः इत्युक्ते सत्यः इति सत्यः यत् सत् भवति सत् सर्वदा भवति। अस्माकं शरीराणि किञ्चित् कालं यावत् तिष्ठन्ति अनन्तरं नश्यन्ति एवं एवं न भवति। नित्यः सर्वदा वर्तते एव नित्यः सर्वदा अस्तित्वम् अस्तित्वम् अस्ति भाति इति वदामः खलु अस्ति भाति इति। शुद्धः शुद्धः इत्युक्ते अस्माकं सर्वेषामपि सर्वेषां भूतानाम् अन्तःकरणे रागादिमालिन्यं वर्तते रागद्वेषादिमालिन्यं वर्तते परन्तु शुद्धः इत्युक्ते तत्र अन्तःकरणं शुद्धचैतन्ये अन्तःकरणमिति प्रत्येकरूपेण न भवति। शुद्धचैतन्ये यत् अनन्तं चैतन्यं भवति यत् परिच्छिन्नं चैतन्यं भवति एकस्मिन् उपाधौ तदानीं तस्य किं भवति तस्य अन्तःकरणमिति भवति। पिपीलिका तस्य अन्तःकरणं भवति मशकः अन्तःकरणं भवति मनुष्यः अन्तःकरणं भवति परन्तु अनन्ते अन्तःकरणं किं करोति अन्यानि वस्तूनि पश्यति अन्यान् सर्वान् पश्यति परन्तु अत्र यत्र अनन्त्यं वर्तते अनन्ते तत्र किम् अन्तःकरणस्य प्रसक्तिः न भवति खलु। अतः मालिन्यादि रागादि मालिन्यानि न भवन्ति मालिन्यं न भवति अत एव शुद्धः इति। जीवानाम् अन्तःकरणेषु यत् मालिन्यं वर्तते तत् मालिन्यं न वर्तते इति मालिन्यरहितः इत्येवम्। अनन्तरं किं बुद्धः बुद्धः इत्युक्ते ज्ञानस्वरूपः। अस्माकमपि ज्ञानं वर्तते परन्तु अस्माकं ज्ञाने किं भवति अस्माकं ज्ञाने ज्ञानं ज्ञेयं ज्ञाता इति त्रिपुटी भवति। ज्ञानं वर्तते ज्ञानम् एकं ज्ञाता अहं ज्ञाता तत्र किमपि वस्तु ज्ञेयं ज्ञानम् इति तत्र मध्ये ज्ञानप्रक्रिया भवति एवं तत्र त्रिपुटी भवति परन्तु अनन्ते अनन्ते त्रिपुटी न भवति। यत् अनन्तं चैतन्यं वर्तते तत्र त्रिपुटी ज्ञेयम् अन्यत् किमपि नास्ति ज्ञेयं किमपि अन्यत् नास्ति स्वस्मिन्नपि तत्र भेदः नास्ति। यथा वृक्षस्य वस्तुगत तत्र वृक्षे एव शाखाः फलानि इति भेदः वर्तते खलु एवं स्वस्मिन्नपि भेदः नास्ति शुद्धं चैतन्यम् एव वर्तते।
अतः बुद्धः शुद्धज्ञानस्वरूपः इति। नित्यशुद्धबुद्धमुक्त मुक्तशब्दस्य अर्थः कः? वयं सर्वेपि जननमरणचक्रे बद्धाः, अज्ञानेन बद्धाः, अज्ञानवशात् मोहं प्राप्ताः। इदं शरीरमेव अहम् इति मोहं प्राप्ताः वयं। शरीरेण तादात्म्यं प्राप्ताः, देहेन्द्रियसङ्घातेन सह तादात्म्यं प्राप्ताः। परन्तु तत्र मुक्तः इत्युक्ते परमात्मा मायातीतः इति कारणात् तत्र माया इत्युक्ते यदा वयं सर्वे बद्धाः एवं न भवति। अत एव नित्यशुद्धबुद्धमुक्तस्वभावः इति शङ्कराचार्याः वदन्ति। उत्तमः पुरुषः तु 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 इति शब्दः यदा आगच्छति तदा पूर्वोक्ताभ्यां विलक्षणं किञ्चित् अन्यत् अत्र उच्यते इति विषयः खलु। अन्यः अन्यः इत्युक्ते षराक्षराभ्याम् अन्यः निरुपाधिः इति। निरुपाधिः इति एक एव चैतन्यं विविध रूपेषु दृश्यते इति एव। उत्तमः पुरुषस्त्वन्यः परमात्मा। परमात्मा परम प्लस् आत्मा इति खलु। अत्र शङ्कराचार्याः परमश्च असौ आत्मा च इति लिखन्ति। परमात्मा परमश्च असौ आत्मा इत्युक्ते परमः उत्कृष्टः कस्मात् इत्युक्ते अविद्या कृत आत्मभ्यः इति ते लिखन्ति। अविद्या कृत देहादि देहादि अविद्याकृत आत्मभ्यः। देहमपि देहात्मा इति वदामः खलु। अन्नमयकोशः अपि अन्नमयकोशः अपि आत्मा इति वदामः। ततो अन्तः किं तैत्तिरीयोपनिषदि वाक्यं वर्तते खलु। अन्योऽन्तरात्मा मनोमयः इत्येवं वर्तते। अन्योऽन्तरात्मा विज्ञानमयः इति। विज्ञानमयः प्राण अन्योऽन्तरात्मा प्राणमयः इति प्रथमः। अन्नमयकोशमपि आत्मा इति वदामः। अन्नमयात्मा प्राणमयात्मा मनोमयात्मा इत्येवं वदामः खलु। अतः एव शङ्कराचार्याः लिखन्ति असौ देहादि अविद्याकृत आत्मभ्यः। एते सर्वे आत्मानः अविद्याकृताः। अत एव तेभ्यः सर्वेभ्यः विलक्षणः इति। परमः असौ आत्मा च। आत्मा इति शब्देन चेतनः, चैतनत्वमेव। आत्मा शब्देन चेतनत्वम् अर्थात् प्रत्यक् चेतनः इति शङ्कराचार्याः लिखन्ति। प्रत्यक् सर्वेभ्यः प्रत्यक्। अन्नमयकोशात् प्रत्यक्, प्राणमयकोशात् प्रत्यक्, मनोमयकोशात् प्रत्यक् इत्येवम् आनन्दमयकोशादपि प्रत्यक् इति। आनन्दमयत्वं तत्र वर्तते, परन्तु कोशात् तस्मादपि प्रत्यक्। अन्तश्चेतनः यत् सर्वाणि प्रकाशयति, सर्वाणि शरीराणि प्रकाशयति इति अत्र विषयः। प्रत्यक् चेतनः इति सर्वेषां प्राणिनां चेतनेत्यभिधीयते इति वयं पठामः खलु तत्र चण्डीपाठे। एवं चेतन प्रत्यक् चेतनारूपेण पञ्चकोशेभ्यः प्रत्यक् वर्तते इति। परमात्मा इति उदाहृतः। उदाहृतः इत्युक्ते इति उक्तः इति ज्ञातः इति वा। यः लोकत्रयम् आविश्य। लोकत्रयम् इत्युक्ते सामान्यतः वयं भूर्भुवस्सुवः इति वदामः खलु। शङ्कराचार्याः अपि एवमेव लिखन्ति। परन्तु शङ्करानन्दानां व्याख्यायां लोकाः लोक्यन्ते ज्ञायन्ते इति लोकाः। शङ्कराचार्याणां वाक्यमेव एतत्। कुत्र इत्युक्ते तत्र ईशावास्योपनिषद्भाष्ये लोक्यते इति लोकः इति शङ्कराचार्याः लिखन्ति खलु। तदेव वाक्यमत्र स्वीकृत्य लोकाः लोक्यन्ते ज्ञायन्ते इति लोकाः। किं तत् कानि के ते इत्युक्ते स्थूलसूक्ष्मकारणदेहाः इति ते लिखन्ति शङ्करानन्दमहाशयाः। स्थूलसूक्ष्मकारणदेहाः एवमपि ज्ञातुं शक्नुमः। भूर्भुवस्सुवः इति यदा वदामः न केवलं त्रयः लोकाः। अस्माकं पुराणेषु चतुर्दश भुवनानि इति वदामः। सप्त ऊर्ध्वलोकाः, सप्त अधोलोकाः इति वदामः खलु। अतः यदा भूर्भुवस्सुवः इति स्वीकृतं तदा अन्येषां सर्वेषामपि उपलक्षणम् इति। उपलक्षणम् इति शब्दं वयं जानीमः। उपलक्षणम् इत्युक्ते यदि एकम् इन्द्रियम् उक्तं चेत् अन्यानि इन्द्रियाण्यपि स्वीक्रियन्ते। एकः लोकः उक्तश्चेत् अन्ये लोकाः अपि स्वीक्रियन्ते। एवं किम् उपलक्षणम् इति वदामः। एवं स्वीकर्तुं शक्नुमः। अथवा शङ्करानन्दैः यथा लिखितं तत्र तथापि स्वीकर्तुं शक्नुमः। यावत्पर्यन्तं सिद्धान्तस्य भङ्गः न भवति तावत् तथा स्वीकर्तुं शक्नुमः। यो लोकत्रयम् आविश्य इत्युक्ते प्रविश्य, विषधातुः प्रविश्य इति।
आविश्य प्रविश्य आविश्य गाम् आविश्य च भूतानि इति पूर्वमपि एकस्मिन् पूर्वश्लोके वयं दृष्टवन्तः। व्याप्य इति आविश्य इत्युक्ते सम्पूर्णरूपेण व्याप्य, न द्वारे प्रविष्टवान् इति न। कस्मिंश्चित् द्वारे यथा वयं गृहे प्रविशामः द्वारे द्वारेण एवं प्रविष्टवान् इति न, सर्वं व्याप्य इति, सर्वं सर्वत्र व्याप्य, यथा आकाशः आकाशः यथा सर्वत्र व्याप्तः इति, न तु द्वारे प्रविष्टः सर्वत्र व्याप्तः इति वदामः। एवमेव परमात्मा अपि सर्वत्र व्याप्तः, आविश्य व्याप्य बिभर्ति, भ्रूयि भ्रूयि धारणपोषणयोः इति अस्ति खलु। धारणपोषणयोः अर्थात् सत्ता स्फूर्ति प्रदानेन इति लिखन्ति व्याख्याकारः। सत्ता सत्ता इत्युक्ते अस्माकं सत्, सत् इत्युक्ते किम् अस्ति, अस्ति इति अस्तित्वम्, एक्सिस्टेन्स् इति वदामः। सत्ता स्फूर्ति, स्फूर्ति इत्युक्ते ज्ञानं, स्फुरणं, स्फूर्ति इत्युक्ते स्फुरणं। स्फूर्ति इति तेलुगुभाषायां वयम् इन्स्पिरेशन् इत्यस्मिन् अर्थे वयं तस्य प्रयोगं कुर्मः, परन्तु स्फूर्तिशब्देन इन्स्पिरेशन् इति न स्वीकरणीयं, स्फुरणम् अर्थात् चित्, अर्थात् चित् सत्, सत्ता इत्युक्ते सत्, अर्थात् स्फुरणम् इत्युक्ते चित्, सत् चित् प्रदानेन। एवं बिभर्ति अव्ययम्, अव्ययः ईश्वरः, ईश्वरः इत्युक्ते तत्र शङ्कराचार्याः नारायणाख्यः इति लिखन्ति। नारायणः इत्युक्ते वयं शङ्कराचार्याः वैष्णवाः इति वा, नारायण इत्युक्ते तत्र शेषसेनः इति वा न स्वीकरणीयं। नारायणः इत्युक्ते परमात्मा इत्येव स्वीकरणीयं। तत्र किम्, ईश्वरः सर्वज्ञः नारायणाख्यः ईशनशीलः इति। अनन्तरवाक्ये एव शङ्कराचार्याः लिखन्ति यथा व्याख्यातस्य ईश्वरस्य पुरुषोत्तमः इति इत्येतत् नाम प्रसिद्धम् इत्यपि ते लिखन्ति अनन्तरवाक्ये एव। अतः ईश्वरः इति यदा वदति, नारायणः इति यदा वदति, परमेश्वरः इति यदा वदति, पुरुषोत्तमः इति यदा वदति, सर्वाणि एकस्यैव परमात्मनः एव नामानि इति। बिभर्ति अव्ययः ईश्वरः, अत्र विषयः किं, विषयः कः इत्युक्ते परमात्मा केवल चिन्मात्रः, अविकारी, अकर्ता, तथापि मायाशक्तिबलेन सर्वेषु उपाधिषु भिन्नभिन्नरूपेण दृश्यते इति, आविर्भवति अथवा दृश्यते इति वा। अनन्तरश्लोकं पठतु श्रीनिवास। यस्मात् क्षरमतीतोऽहम्। तथैव आचार्य। यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः। यस्मात् क्षरम् अतीतः अहम्, अक्षरात् अपि च उत्तमः, अतः अस्मि लोके वेदे च प्रथितः पुरुषोत्तमः। पुरुषोत्तमः इति एक एव शब्दः। यस्मात् क्षरम् अतीतः, क्षरम् इत्युक्ते किम्, न केवलं जीवः इत्यपि स्वीकर्तुं शक्नुमः। अत्र शङ्कराचार्याः संसारमायावृक्षम् इति लिखन्ति, वृक्षः इति लिखन्ति। संसारमायावृक्षः सर्वेषां भूतानां, सर्वाणि भूतानि स्वीकृत्य समष्टिरूपेण वक्तव्यः चेत् किं वक्तुं शक्नुमः, संसारवृक्षः इति। तस्मिन् संसारवृक्षे अनेके जीवाः सन्ति, सर्वे प्राणिनः सन्ति, सर्वे प्राणिनः तत्र सन्ति इति। संसारमायावृक्षः अश्वत्थः इति। यस्मात् क्षरम् अतीतः, क्षरम् इति कार्योपाधिः खलु। कार्योपाधिः इत्युक्ते शरीरं, शरीरं किं भवति, पक्षिवत् एकस्मात् नीडात् अन्यत् नीडं प्रविशति, ततः किञ्चित् कालम् उषित्वा म्रियते, अनन्तरम् अन्यस्मिन् नीडे प्रविशति, अनन्तरम् अन्यस्मिन् नीडे, नीड इत्युक्ते नेस्ट्, नेस्ट् मध्ये यथा पक्षी नीडात् नीडं प्रविशति, एकस्मिन् जन्मनि एकस्मिन् वंशे वा कुले वा एकस्मिन् स्थले वा जातः, अन्यस्मिन् जन्मनि अन्यस्मिन् स्थले जातः, स एव तदेव नीडम् इति वक्तुं शक्नुमः। नीडम् इत्युक्ते नेस्ट् इति। इत्येवं संसारमायावृक्षः इति शङ्कराचार्याः लिखन्ति। वरं पश्यामः।
यस्मात् क्षरं संसारमायावृक्षम् अश्वत्थाख्यम् अतिक्रान्तः अहम्। संसारमायावृक्षात् अतिक्रान्तः इति यस्मात् क्षरम् अतीतः अहम्। अध्यायस्य आरम्भे वृक्षस्य कल्पना कृता खलु, तदेव पुनः आनयति। जस्ट् केवलं स्मारयितुं अध्यायस्य आरम्भे वृक्षरूपवर्णना कृता खलु, तत् सः विषयः अन्यः, अत्र विषयः अन्यः इति न। अत्र यत् पूर्वमुक्तं स एव अत्र विषयः इति। यत्र यत् उपक्रमः उपसंहारः इति वदामः खलु, उपक्रमे एव विषयः आसीत्, तत्र उपसंहारेपि स एव विषयः अस्ति इत्यत्र विषयः। यस्मात् क्षरम् अतीतोऽहम् केवलं स्मारयति। यत् पूर्वमुक्तं तदेव अत्र द्रष्टव्यमिति। क्षरम् अतीतः अहम्, संसारवृक्षम् अहम् अतीतः। अहम् इत्युक्ते परमात्मा। अक्षरात् अपि, अक्षरः इत्युक्ते अत्र ईश्वरः, ईश्वरोपाधिः, जीवोपाधिः ईश्वरोपाधिः, अथवा कार्योपाधिः कारणोपाधिः। उपाधिद्वयात् विलक्षणः अहम् इति। एते द्वे अपि उपाधिः खलु, जीवोपाधिः ईश्वरोपाधिः। अक्षरात्, अक्षरमित्युक्ते वृक्षस्य बीजः। पूर्वश्लोके किं दृष्टमस्माभिः? वृक्षस्य बीजः, वृक्षं वर्तते, वृक्षः वर्तते, वृक्षस्य बीजः कः इत्युक्ते परमात्मा एव। बीजः इति शब्देन ईश्वरः स्वीकरणीयः। वृक्षः वर्तते, वृक्षस्य बीजः कुत्र अस्ति इत्युक्ते तत् मायावच्छिन्न ईश्वरः एव वृक्षस्य बीजः, कारणोपाधिः। तस्मादपि च उत्तमः। उत्तमः इत्युक्ते उपाधिदोषैः, उपाधिदोषैः अस्पृष्टः इति। शङ्कराचार्याः किं लिखन्ति तत्र? उत्तमः उत्कृष्टतमः, उत्तमः उत्कृष्टतमः प्रतिपदतः शराशराभ्याम् उत्तमः पुरुषः। अर्थात् दोषाः तत्र न भवन्ति इति। उपाधिषु दोषाः भवन्ति खलु, एवं दोषाः न भवन्ति इति। अक्षरादपि च उत्तमः। अतः अस्मि लोके च वेदे च। लोके च वेदे च इत्युक्ते, लोके इत्युक्ते लोके च वेदे च इति प्रयोगात् वेदः अलौकिकः इत्यपि तत्र तत्र विषयः सूचितः। वेदः इति अलौकिकः। ऋषिभिः तपसा तपसा लेभिरे इति, ऋषयः तपसा लेभिरे इति किमपि वाक्यं वर्तते। तपसा लेभिरे इत्युक्ते तपसा लब्धवन्तः इत्युक्ते इति अर्थः। तत्र ऋषयः तपः कृत्वा ब्रह्मणसकाशात् साक्षात् लेभिरे, लेभिरे इत्युक्ते प्राप्तवन्तः इति। अत एव लोके च वेदे च इति द्विधा उक्तमस्ति अत्र। लोके इत्युक्ते वेदं वेदः अस्ति। वेदः इत्युक्ते अस्माकं मूलग्रन्थाः एव। ततः वेदे यद् उक्तं तदेव स्मृत्वा, स्मृति इति स्मृतिग्रन्थाः इति वर्तन्ते खलु। स्मृतिग्रन्थाः वर्तन्ते। स्मृतिग्रन्थेषु किं यत् वेदे उक्तं तदेव स्मृतिग्रन्थेषु प्रपञ्चितं दृश्यते। प्रपञ्चितम् इत्युक्ते एक्स्पाण्डेड् इति, एलाबोरेटेड् इति वा। एवं लोके इत्युक्ते कवीनां काव्यादिषु अथवा पुराणादिषु अथवा इतिहासादिषु, इतिहासपुराणानि सन्ति खलु, ताभ्यां वेदं समुपबृंहयेत् इति इत्यपि वाक्यं वर्तते व्यास मुनेः। इतिहासपुराणाभ्यां वेदं समुपबृंहयेत् इति वाक्यं महाभारते प्रथमाध्याये एव वर्तते। एवं लोके च, एवमेव वेदे च, ऋगादिवेदेषु, ऋग्यजुस्सामादिवेदेषु वेदेषु च प्रथितः। प्रथितः इत्युक्ते प्रख्यातः इति। प्रथा इति शब्दः वर्तते। प्रथा इत्युक्ते कीर्तिः, ख्यातिः इति। प्रथितः इत्युक्ते ख्यातः, ख्यातिः, ख्यातः, प्रख्यातिः, प्रख्यातः इति वयं वदामः खलु। प्रख्यातिः, प्रख्यातः इति। एवं प्रथितः, प्रथा वर्तते। प्रथितः इत्युक्ते कीर्तितः अथवा प्रख्यातः इति वा। प्रख्यातः पुरुषोत्तमः। अहं पुरुषोत्तमः। पूर्वश्लोके यदुक्तम् उत्तमः पुरुषस्त्वन्यः इति उक्तवान् खलु, उत्तमः पुरुषः इति। स एव अत्र पुरुषोत्तमः इति उक्तवान् इति उक्तः। अत्र पूर्वश्लोके उत्तमः पुरुषः इति उक्तं खलु, स एव अत्र पुरुषोत्तमः इति। पुरुषाणाम् उत्तमः, पुरुषेषु उत्तमः इति न वक्तव्यमस्ति। कस्मात् कारणात् इत्युक्ते बहवः पुरुषाः तत्र न सन्ति। एकमेव वस्तु, एक एव पुरुषः बहुधा दृश्यते इति। यथा शङ्कराचार्याः तत्र किम् उक्तवन्तः, परमात्मा इत्यत्र
परमश्चासौ आत्मा च इति उक्तवान् खलु शङ्कराचार्यः। एवमेव अत्रापि पुरुषश्च असौ उत्तमः इति अत्र स्वीकृतमस्ति। पुरुषश्च असौ उत्तमः इति एकमेव तत्त्वं बहुधा प्रकाशते इति। क्षरः इति जीवः जडप्रकृत्या तादात्म्यं प्राप्नोति, अतः क्षरः। ततः उत्तमः अक्षरादपि च उत्तमः। अत एव लोके च वेदेश इत्युक्ते वेदे लोके च पुराणेषु इतिहासेषु इत्यादिषु अनन्तरं वेदेषु उपनिषत्सु इत्यपि एवम् अहं प्रथितः प्रख्यातः पुरुषोत्तमः इति। वेदाः सर्वेपि मां पुरुषोत्तमः इति वदन्ति इति। अनन्तरश्लोकं पठतु श्रीनिवास। अनन्तरश्लोकं पठितुं शक्नुमः। यो पठेमि मामेवम् असम्मूढो। यो मामेवमसम्मूढो जानाति पुरुषोत्तमम् स सर्वविद् भजति मां सर्वभावेन भारत। यः माम् एवम् असम्मूढः, यः माम् एवम् असम्मूढः इति एक एव शब्दः, जानाति पुरुषोत्तमम्, पुरुषोत्तमं जानाति, सः सर्ववित् भजति माम् सर्वभावेन। सर्वभावेन इति एकः शब्दः, सर्वभावेन हे भारत, हे अर्जुन इति। अत्र विषयः इदानीं पश्यामः। यः माम् एवम्, इदानीं साधकस्य विषये वदति। साधक वयं सर्वेपि साधकाः खलु। साधकानां विषये वदति। यः माम् एवम् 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 इत्युक्ते पूर्वोक्तप्रकारेण इति। क्षरः जीवः वर्तते, क्षरः पुरुषः वर्तते, अक्षरः पुरुषः वर्तते, ताभ्यां विलक्षणः अन्यः पुरुषोत्तमः वर्तते इति एवम् इत्येवं प्रकारेण असम्मूढः इत्युक्ते मोहरहितः इति। मुहुः इति धातुः खलु। मुहुः धातोः मुहुः प्लस् त मूढ भवति खलु। तप्रत्ययः मूढ इत्युक्ते मोहेन पतितवान् इति। मोहवशात् मोहवशमापन्नः इति मुहुः धातोः एव। मूढः इत्युक्ते मोहं प्राप्तः। अर्थात् किं, वस्तु स्वरूपम् एकं वर्तते, सः अन्यथा भावयति, अन्यथा चिन्तयति। मम स्वरूपम् अन्यत् वर्तते, परन्तु अहम् एतं शरीरमेव अहम् इति चिन्तयामि। मम स्वरूपं तु नित्यशुद्ध बुद्धमुक्तस्वभावं ब्रह्म। परन्तु अहं किं चिन्तयामि, देहेन्द्रियसङ्घातः एव अहम् इति अहं चिन्तयामि। अहम् एवम् अमुकः, अहम् अस्मिन् देशे जातः, अहम् अस्मिन् वंशे कुले वा जातः इत्येवम् अहं चिन्तयामि खलु। स एव मोहः इति। यः असम्मूढः इत्युक्ते देहात्मभावं परित्यज्य किं देशाभिमानं वा कुलाभिमानं वा सर्वविध अभिमानानि सन्ति खलु। तत् सर्वमपि परित्यज्य असम्मूढ स्वरूपविस्मरणं नास्त्येव। स्वरूपस्मरणं सर्वदा वर्तते। एवम् असम्मूढः एवं मोहराहित्यमेव अत्र उच्यते। यः माम् एवम् असम्मूढः कथं जायते, कथं असम्मूढत्वं जायते इत्युक्ते शङ्करानन्दव्याख्यायां वयं पश्यामः परमेश्वरप्रसादात् इति। परमेश्वरप्रसादात् किं भवति, चित्तशुद्धिं प्राप्य। परमेश्वरप्रसादात् किं भवति, चित्तशुद्धिः प्राप्यते। एवम् अनन्तरं गुरोः प्राप्तिरपि अपेक्षिता। उत्तमगुरुं प्राप्य एवमेव तस्य सकाशात् श्रवणं मननादिकं कृत्वा अनन्तरम् आत्मानुसन्धानमपि कृत्वा एतानि सर्वाण्यपि अपेक्षितानि खलु। चित्तशुद्धिः अपेक्षिता, वैराग्येन सह ज्ञानं वैराग्यं द्वयोः अभ्यासः। एतत् सर्वमपि गुरोः कृपया, परमात्मनः कृपया इति ते लिखन्ति तत्र शङ्करानन्दव्याख्यायाम्। एवम् असम्मूढः परमेश्वरकृपया एवं भवति। जानाति, जानाति इत्युक्ते किम्, कश्चित् वर्तते परमेश्वरः इति न, अहमेव तत् तत्त्वम् इति। कश्चित् पुरुषोत्तमः वर्तते इति न, अहं ब्रह्मास्मि इति जानाति इति ज्ञातव्यमस्ति। अहं ब्रह्मास्मि इति यः जानाति, अयमहमस्मि इति शङ्कराचार्याः लिखन्ति। अयम् अहमस्मि, अयम् इत्युक्ते अयं परमात्मा, अयं पुरुषोत्तमः, अहमस्मि इति जानाति इति। अहमस्मि इति जानाति पुरुषोत्तमम्, आत्मानं पुरुषोत्तमं जानाति इति। आत्मानं यः मनुष्यः पुरुषोत्तमं जानाति, सः सर्ववित्,
स एव सर्ववित्। स एव सर्ववित् इति शब्दस्य अर्थः कः? सर्वं ब्रह्म इति जानाति इति सर्ववित्। सर्ववित् इत्युक्ते सर्वं जानाति। सर्वं कथं जानाति? इदम् एकं वस्तु, अन्यत् अन्यद् वस्तु, अन्यत् अन्यद् वस्तु, अयं हिन्दू, अयं क्रिस्टियन्, अयम् अन्यः, अयं म्लेच्छः इत्यादि भावनाः न भवन्ति अस्माकं सिद्धान्ते। अन्येषां सिद्धान्ते भवन्ति, परन्तु सिद्धान्तेषु भवन्ति, परन्तु अस्माकं सिद्धान्ते एवं नास्ति खलु। अस्माकं सिद्धान्ते सर्वत्र ब्रह्मदृष्टिरेव कर्तव्या इति अस्माकं ग्रन्थाः वदन्ति। अत एव स सर्ववित्, सर्वं ब्रह्मैव इति जानाति, स सर्ववित्। भजति मां, भजति शब्दस्य शङ्कराचार्याः सेवते इति लिखन्ति। तत्र सेवते इत्युक्ते तत्र किं द्वैतस्य प्रसक्तिः दृश्यते अत्र, परन्तु द्वैतरूपेण न सेवते। द्वैतरूपेण न सेवते। अत्र शङ्करानन्द महाभाष्ये शङ्करानन्दव्याख्यायां ते किञ्चित् तस्य व्याख्यानं कुर्वन्ति। सदा माम् अनुसन्धत्ते, अनुसन्धानं करोति इति ते लिखन्ति। सदा माम् अनुसन्धत्ते इत्युक्ते अनुसन्धानं करोति, आत्मानुसन्धानम् इति उक्तं खलु। भजते इत्युक्ते सेवते। तत्र परमेश्वरः अन्यः, अहमन्यः इति तत्र प्रार्थना वा पूजा वा न भवति। भक्तिभावेन, प्रेमलक्षणेन भक्तियोगेन इति मधुसूदनाचार्याः लिखन्ति। प्रेमलक्षणेन भक्तियोगेन इति ते लिखन्ति। परन्तु सर्वत्रापि अस्माभिः किं ज्ञातव्यम् इत्युक्ते द्वैतबुद्धिः नास्ति इत्येव तत्र। द्वैतबुद्धिरहितः, रहितरूपेण द्वैतबुद्धि रहितेन अन्तःकरणेन तत्र किं भवति? तत्र भजनम् इत्युक्ते आत्मानुसन्धानं भवति। कस्मात् कारणात् इत्युक्ते यदि वयम् आत्मानुसन्धानं न कुर्मः तदा ज्ञानाभ्यासः इति यदा न कुर्मः तदा किं भवति? पुनः कस्मिंश्चित् समये किञ्चन वासनानाम् उद्बोधः भवति। यदा वासनाः उद्बुद्धाः भवन्ति ततः पुनः रक्तबीजादि असुराः उत्पद्यन्ते। एवं वयम् अन्यत्र नीताः भवामः। एवं मा भूत् इति, एवं मा भवतु। अत्र शङ्करानन्दव्याख्यायां ज्ञान तत् फल प्रतिबन्धराहित्याय इति लिखन्ति ते। ज्ञान तत्फल प्रतिबन्ध किं ज्ञानस्य प्रतिबन्धकानि भवन्ति खलु। प्रतिबन्धकाः इत्युक्ते अस्माकं वासनाः एव। वासनाः उद्बुद्धानि भवन्ति। तत् निवारणाय आत्मानुसन्धानं करणीयम् इति। यदि आत्मानुसन्धानं न कुर्मः तदा विस्मरणं भवति, ज्ञानस्यापि विस्मरणं भवति। अत एव एवं मा भूत् इति भावनया अत्र स सर्ववित् भजति मां सर्वभावेन। सर्वभावेन इत्युक्ते इदं सर्वम् आत्मा एव इति बुद्ध्या। सर्वभावेन इत्युक्ते सर्वं खल्विदं ब्रह्म इति भावेन इति। सर्वं खल्विदं ब्रह्म इति वाक्यं वर्तते। सर्वं यत् दृश्यते विश्वं विष्णुः इति विष्णुसहस्रनाम स्तोत्रे वयं पश्यामः खलु। विश्वमेव विष्णुः इति। एवं भावनया, अनेन भावनया भावनया द्रष्टव्यः इति। स सर्वभावेन इदं सर्वम् आत्मैव इति बुद्ध्या सर्वात्मभावेन इति। सर्वभावेन हे भारत। तत्र ज्ञानिनः किं भावयन्, किं चिन्तयन्ति इत्युक्ते अयम् आत्मा अथवा अयं पुरुषोत्तमः अहमेव इति भावनया। न केवलमहं, सर्वभावेन सर्वत्रापि तस्य ब्रह्मबुद्धिः भवति इति अत्र विषयः। अन्तिमश्लोकः वर्तते। अन्तिमश्लोकं किम् अनन्तरकक्षायां पठामः। अध्यायस्य सिंहावलोकनमपि करिष्यामः। तत्र विरमामः इति मन्ये। तत्र प्रश्नः, कश्चित् प्रश्नः वर्तते वा? धन्यवादः आचार्य। प्रश्नः नास्ति आचार्य। तर्हि अत्र विरमामः। हरिः ओम् तत्सत्।